कुमारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः रामः कृपारामो महाराम धनुर्धरः पर्वतः पर्वतकारो गोयोगयो द्विजप्रियः गौरीवो दिवसो दिव्यो भव्यो भावि भयापः सहितो भक्ता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्भी गर्भितलोचनाः जीवनो जीवनान्तकः जमो जमानि जमनो जामि जामुनिधायकः पंशुलिः पंशुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रिकामाळी माळी माळङ्गुजाश्रयः सत्यवती सुताः अमरारि निहन्ता च सुधा सिन्धुर्विभूतयः चन्द्रो रविः शिवः सूरी चक्रिते गदाधरः श्रीकर्ता श्रीपतिः श्रीधरः श्रीदेवो देवकीसुतः श्रीपतिः कुशलिकाक्षः पद्मनाभो जगत्पतिः वासुदेव प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदविद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनंत निर्गुण नित्यो निर्विकल्पो निरंजनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः सर्वभौमो वैकुंठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः गर्भसम्भूतो यशोदावत्सलो हरिः शिवः संकर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणो नायको नित्यो नीलजिमुतसन्निभः कलाक्षश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः विषपासो वासुदेव प्रियात्मज वसुदेव प्रियात्मजः गोपकुमारार्यो नवनीतासनो विभुः पुराण पुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः